श्रीगुरुभ्यो नमः हरिः ओन्द्रां दत्तात्रेयाय नमः आदौ ब्रह्ममुनीश्वरं हरिहरं सत्वं व्रजस्तामसम् च त्रिलोकपावनकरं त्रैमूर्तिरक्षाकरम् भक्तानामभयार्थरूपसहितं सोऽहं स्वयं भावयन् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् विश्वं विष्णुमयं स्वयं शिवमयं ब्रह्मा मुनीन्द्रामयम् ब्रह्मेन्द्रादिसुरोगणार्चितमयं सत्यं समुद्रामयं सप्तं लोकमयं स्वयं जनमयं मध्यादिवृक्षामयं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् आदित्यादिग्रहस्वधा ऋषिगणं वेदोक्तमार्गे स्वयम् वेदं शास्त्रपुराणपुण्यकथितं ज्योतिःस्वरूपं शिवम् एवं शास्त्रस्वरूपया त्रयगुणैस्त्रैलोक्यरक्षाकरम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् उत्पत्तिस्थितिनाशकारणकरं कैवल्यमोक्षाकरम् कैलासादिनिवासिनं शशिधरं रुद्राक्षमालागम् हस्ते चापधनुशरांश्च मुसलं खट्वाङ्गचर्माधरम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् शुद्धं चित्तमयं सुवर्णमयदं बुद्धिं प्रकाशामयम् भोग्यं भोगमयं निराहतमयं मुक्तिप्रसन्नामयम् दत्तं दत्तमयं दिगम्बरमयं ब्रह्माण्डसाक्षात्करम् दत्त ब्रह्माण्डसाक्षात्करम्बरं वसतु मे चित्ते महत्सुन्दरम् सोऽहं रूपमयं परात्परमयं निस्सङ्गनिर्लिप्तकम् नित्यं शुद्धनिरञ्जनं निजगुरुम् नित्योत्सवं मङ्गलम् सत्यं ज्ञानमनन्तब्रह्महृदयम् व्याप्तं परो दैवतं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् काशायं करदण्डधारपुरुषं रुद्राक्षमालागम् भस्मोद्धूलितलोचनं कमलजम् उल्हापुरीभिक्षणम् काशीस्नानजपादिकं यदि गुरुं तन्माहुरीवासितम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् कृष्णातीरनिवासिनं निजपदं भक्तार्थसिद्धिप्रदम् मुक्तिं दत्तदिगम्बरं यदि गुरुं नास्तीति लोकाञ्जनम् सत्यं सत्यमसत्यलोकमहिमा प्राप्तव्यभाग्योदयम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीदत्ताष्टकं सम्पूर्णम्